Hi friends, let's visit Jagannath Temple located at Aurora, a suburb of Chicago. This temple is managed by trustee of Shri Jagannath Society of Greater Chicago, a group of Odia people. Link of the details is in description. It's also snow time, so let's have some fun around temple. Jai Jagannath. श्री जगन्नाथालय शर्वरिणां संवत्सरे मासोत्तममासे पौषमासे शुक्लपक्षे उत्तराणि हेमन्तर्तौ अद्य वासरक्तायाम् अद्य रविवासरक्तायाम् शुभतृतीयां तृतीयाय सकलमङ्गुष्ठाभ्यां नमः तर्जनीभ्यां नमः भगवते मन्त्रमाभ्यां नमः वासुदेवां नामिकाभ्यां नमः नमः भगवते वासुदेवाय करुष्टार्थं नमो नमः अङ्गन्यासामुदयाय नमः शिरसे स्वाहा शिखाय औषधाय कवचाय हुम नेत्र औषधस्त्राय बलंच शुभ्रवर्णां शरदिन्दुसुप्रभां कैलासं शिखराकारां मणिवस्त्रां नीलाम्बरवच्चोकं महामूसलधारणं महाबलं हरं श्रीं भुवनेशपूजाकरपणिनियुगा ॐ रामङ्गुष्ठाभ्यां नमः हरिं त्रिजनेभ्यां नमः ॐ हुं मध्यमाभ्यां नमः ॐ हिमनङ्गाभ्यां नमः अङ्गुष्ठाभ्यां कारातरष्टाभ्यो नमो नमः अङ्गन्यासामुदयाय नमः शिरसे स्वाहां शिखायौषधम् Nicely. Sadly.